एकचत्वारिंशः सर्गः प्रमदावनभञ्जनम् स च वाग्भिः प्रशस्ताभिः गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदम् कार्यम् दृष्टेयमसि ते क्षणा त्रीनुपायानतिक्रम्य चतुर्थ इव दृश्यते न रामरक्षस्सु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीराश्च रणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्दवम् कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन स कार्यम् कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थम् बहुधा भेद स समर्थोऽर्थसाधने इहैव तावत् कृतनिश्चयो ह्यहम् यदि व्रजेयम् प्लवगेश्वरालयम् परात्मसम्मर्दविशेषतत्त्ववित् ततः कृतम् स्यान्मम भर्तृशासनम् कथम् नु खल्वद्य भवेत् सुखागतम् प्रसह्य युद्धम् मम राक्षसैः सह तथैव कल्वात्मबलम् च सारवत् सम्मानयेन्माम् च रणे दशाननः ततः समासाद्य रणे दशाननम् समन्त्रिवर्गम् सबलप्रयायिनम् हृदि स्थितम् तस्य मतम् बलम् च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमम् वनम् नेत्रमनःकान्तम् नानाद्रुमलतायुतम् इदम् विध्वंसयिष्यामि शुष्कम् वनमिवानलः अस्मिन् भग्ने ततः कोपम् करिष्यति दशाननः ततो महत्शाश्वमहारथद्विपम् बलम् समादेक्ष्यति राक्षसाधिपः त्रिशूलकालाय सपट्टसायुधम् ततो महद्युद्धमिदम् भविष्यति अहम् तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्यम् तद्रावणचोदितम् बलम् सुखम् गमिष्यामि कपीश्वरालयम् ततो मारुतवत् क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेप्तुमथारभम् ततस्तु हनुमान् वीरो बभञ्ज प्रमदावनम् मत्तद्विजसमाघुष्टम् नानाद्रुमलतायुतम् तद्वनम् मथितैर्वृक्षैः भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवाप्रियदर्शनम् नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतम् न बभौ तद्वनम् तत्र दावानलहतम् यथा व्याकुलावरणारेजुः विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नाशितैः महोरगैर्व्यालमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपम् तदभून्महद्वनम् सा विह्वला शोकलताप्रताना वनस्थली शोकलताप्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धिप्रमदावनस्य स तस्य कृत्वार्थपतेर्महाकपिः महद्व्यलीकम् मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलम् स्तोरणमास्थितः कपिः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे प्रमदावनभञ्जनम् नाम
एकचत्वारिंशः सर्गः।